विष्णु सहस्रनाम। ओम वासुदेवो महाविष्णुवर्मन वासो वसु बालचंद्रनिभो बालो बालो भद्रो बालदीपहि बालिद्वा वरण्यो वेद विधि कवि वेदकर्ता वेदरूपो वेद्यो वेदुपरिलुप्तता वेदांग वेद वेदसो बालाधरो बलार्दन अविकारो वरेशश्च वरुणो वरुणाधिप वीर च बृहद्वीरो वंदिता परमेश्वर आत्मा च प्रत्यगात्मा च बृहत्पर पद्मनाभ पद्मनिधि पद्महस्तो गदाधरा धराधरा परमदः परमभूतस्य परमपुरुषोत्तरम् ईश्वर पद्मजंग पुंडरीक पद्ममालाधर प्रिया पद्माक्ष पद्मगर्भश्च पर्जन्य पद्मसंस्थिता अपार परमार्थस्य पराण च परप्रभु पंडितः पंडितश्च पवित्रः पापमर्दकः शुद्धः प्रकाशरूपश्च पवित्रः परिरक्षकः पिपाशा वर्जितः पादः पुरुषः प्रकृतिसतता प्रधानं प्रतिपद्यं पद्मनाभं प्रियं पदा सर्वेश सर्वग्रह सर्वदः सर्वदिति सर्वदः सुर सर्वस्य जगतो धामं सर्वदर्थी च सर्वविद सर्वानुग्रहकृदेव सर्वभूतहिते स्थिता सर्वपूज्यस्य सर्वाध्या सर्वदेव नमस्कृता सर्वजगतो मूलं सकलो निष्कलन्दलः सर्वगुप्ता सर्वनिष्ठ सर्वकारणं कारणं सर्वध्येय सर्वमित्र सर्वदेव स्वरूप पृथक् सर्वाध्यक्ष सुराध्यक्ष सुरासुर नमस्कृतं तुष्टानां चक्षूणां च सर्वदा घान्तोतकः सत्यपालस्य सन्नाभः सिद्ध सिद्धेश वन्दितः सिद्ध साध्य सिद्ध सिद्धि साध्य सिद्धो हितेश्वरा शरणं जगतश्चैव श्रेयश्चैव मेव तैव च शुभकृच्छोभनं सौम्यं सत्यं सत्यप्रकाशनं सत्यस्य संकल्पस्य सत्यवित सत्यदसता धर्मो धर्मी च कर्मी च सर्वकर्म विवर्जितः कर्मकर्ता च कर्म च क्रियाकार्य तथैव च श्रीपति निरपति श्रीमानं सर्वस्य पतिरूपजितः सदेवानां पतिश्चैव वृषणापतिरीडिता पतिहिरण्यगर्भस्य त्रिपुरान्तपरिसत्ततः पशूनां च पतिप्रायो पशूनां पतिरेव च पतिराखण्डल्यस्यैव पतिरुष्णपतिस्तथा वनस्पतीनां च पतिरनिलस्य पतिस्तथा अनलस्य पतिश्चैव यमस्य पतिरेव च कुबेरस्य पतिश्चैव नित्राणां पतिस्तथा औषधीनां पतिश्चैव वृक्षाणां च पतिस्तथा नागानां पतिपति पतिरकर्ष तक्षस्य पतिरेव च सुभद्रस्य पतिश्चैव निप्राणां च पतिस्तथा सुगन्धर्वाणां पतिश्चैव वृक्षाणसूनां पतिरुत्तमः पर्वतानां पतिश्चैव निम्नगानां पतिस्तथा सुराणां च पतिश्रेष्ठं कपिलस्य पतिस्तथा लतानां च पतिश्चैव विरुतां च पतिस्तथा मुनीनां च पतिश्चैव सूर्यस्य पतिरुत्तमः पतिचन्द्रमस्य श्रेष्ठ शुक्रस्य पतिरेव च ग्रहाणां च पतिश्चैव रक्षाणां च पतिस्तथा किन्नराणां पतिश्चैव द्विजानां पतिरुत्तमः सरितां च पतिश्चैव समुद्राणां पतिस्तथा सरसां च पतिश्चैव भूतानां च पतिस्तथा वितालां च पतिश्चैव कुष्माण्डानां पतिस्तथा पक्षिणां च पतिश्रेष्ठं पशूनां पतिरेव च ट्विस्ट महादेव महात्मा महामंगल्यो मेव मंदरमेश्वरः मेरुमर्ता प्रमाणं च माधो मलवर्जिता मालधरो महादेविन पूजिता महाशान्तो महाभागो मधुसूदन एव च महावीर्यो महाप्राणो महाखण्डेव स्पन्दिता मायात्मा माया महाबुद्धियो माया यादु वर्जिता मुनिस्तुत्रो मौनमैत्रो महानासो महानु महाबाहुर्महादान्तो मरणं विवर्जिता महामास्त्रो महात्मा च महाकायो महोदरा महापादो महाग्रीवो महामानी महामना महार्गति महाकीर्ति महारूपो महासुरा मधुश्रीमाधवश्चैव महादेवो महेश्वर मखिज्यो मखिरूपी च माननीयो मखेश्वर महावातो महाभागो महन्तो मनुष्य महानुष्य मनुष्यैव मानवा प्रियङ्कर मृगश्च मृगपूज्यश्च मृगाणां च प्रतिष्ठा बुद्धश्च पतिश्चैव पतिश्चैव बृहस्पति पतिसनस्यरस्रैव राहुकेतो प्रतिष्ठा लक्ष्मणो लक्ष्मणश्चैव लम्बष्ठो तिलस्था नाना अलंकार संयुक्तो नाना चंदन चर्चिता नाना रजोसुवल्दितो नाना पुष्पं शोभिता रामो रामपतिश्चैव सवार्या परमेश्वर रत्नतो रत्नहर्तश्च रूपी रूप विवर्जितः महारूपोग्ररूपश्च सौम्यरूपस्थैव च नीलमेघे निभशुद्ध कालमेघे निभसता धूमवर्णो पीतवर्णो नानारूपो नौनक विरूपो रूपवश्चैव शुक्लवर्णस्थैव च वर्णवर्ण्यो स्वर्णवर्ण्यो सर्वर्ण्यो सर्वर्ण्य महायोगी यज्ञो यज्ञदेव च स्वर्णवर्णवाश्चैव स्वर्णवर्णस्थैव च स्वर्णवर्णवाश्चैव स्वर्णमेखला स्वर्णस्य प्रदाता च स्वर्णस्थैव स्वर्णमुखश्च स्वर्णस्य स्वर्णप्रियत् स्वर्णस्य प्रश्यैव स्वर्णस्थैव च सुपर्णी च महापर्णी सुपर्ण्यस्य च कारणं वेतने अत्यादि आदिरादिकरः शिव
कारणं महतश्च प्रधानस्य च कारणं बुद्धिना कारणं च अक्षराणां कारणं च एवं कारणं मनसता कारणं चेतस्य कारणं भूतानां कारणं ततो कारणं च विवशो आकाशकारणं ततो पृथ्वीकारणं तत्परतः अण्डस्य कारणं च प्रकृतिकारणं तथा तेस्य कारणं च चक्षुषस्य कारणं परं सूत्रस्य कारणं ततः कारणं च ततो जीवात्मकारणं च प्रसन्नस्य कारणं हस्य कारणं ततः पायस्य कारणं तथा वचस्य कारणं ततः पायतो कारणं इन्द्रस्य कारणं कुबेरस्य कारणं यमस्य कारणं च ईशानस्य कारणं ईशानस्य कारणं च वृक्षस्य कारणं प्राणकारणं च श्रेष्ठं धर्मस्य कारणं च कारणं वसुना कारणं परं मनुना कारणं च पक्षिणा कारणं परं मुनिना कारणं श्रेष्ठं योगिना कारणं परं सिद्धना कारणं च वैशाना कारणं किरणा गन्धर्वाणां च कारणं नेतना कारणं च नदीना कारणं परं कारणं च समुद्राणां विचारणा कारणं परं करुणवर्णं लोकानां कारणं तथा पाताल कारणं देवानां कारणं तथा सर्वाणां कारणं च अवसरस्य कारणं तथा वसुना कारणं च अवसरस्य कारणं तथा देहात्मा चेन्द्रियात्मा च आत्मा बुद्धिस्तैव च मनुष्यस्य तथैव आत्मा च आत्मा चेतसा जागृत स्वप्नकात्मा महात्मा प्रस्तुत प्रधानात्मा च आकाशात्मा तथा पृथ्व्या परमात्मा च रस्यात्मा तथैव च गन्धस्य परमात्मा च रूपस्यात्मा परस्तः शब्दात्मा तथैव वागात्मा स्पर्शात्मा परस्तः श्रुतात्मा तत्त्वकात्मा च जीवात्मा परमस्तः घ्राणात्मा च हसात्मा पद्मात्मा परमस्तः उपसंस्थितात्मा व्यापारात्मा परमस्तः इंद्रियात्मा च परमात्मा परमस्तः तस्य प्रजापतिरात्मा सत्यत्मा परमस्तः ईशानात्मा परमात्मा च रौद्र मोक्ष विदति यत्नवाश्च च यत्नमिषि खंडकी मुरांधक हिदन परशीलस्य यतिना च हिते रता यतिरूपी च योगी देव हिति सिद्धि संविमेध च कालस्य उषा मर्म च नितिस्था संवर्तनो मोक्ष करो मोह प्रध्वंसकस्तथा मोहकर्ता च दुष्टान मांड्यो वाड वामुका संवर्ता कालकर्ता च गौतम भृगुंगिरा अत्रे वसश्च पुलापुलस्य कुस्त एव च याज्ञवल्को देवलस्य व्यासस्य पराशरा समर्दस्य गंगयो हितकेशो बृहस्पव केशवक्लेशहन्तो च सुकर्णकर्ण विवर्जितः नारायणो महाभागो प्राणयो पतिरेव च अपानस्य पतिश्च व्यानस्य पतिश्च उदानस्य पतिश्रेष्ठं समानस्य पतिश्च सपतिस्य पतिश्रेष्ठं स्पर्शस्य पतिरेव च रूपाणस्य पतिश्राद्धं खड्गपालिर्हायुध चक्रपाणि कुण्डली च त्रिवस्त्रस्थैव च प्रकृति कौस्तुभग्रीव पीताम्बरधरस्तथा सुरमुखो दुर्मुखश्चैव मुखेन तु विवर्जिता अनन्तोऽनन्तरूपश सुप्नसुरमन्दरा सुखपोलो विष्णु विभूर्जिष्णुर्भार्जिष्णुश्रेषुधिस्तथा हिरण्यकशिपो निहन्ता हिरण्याक्ष विमर्दका निहन्ता पूतनया च भास्करान् विनाशना केसनुदलनश्च मुष्टिकस्य विमर्दका कंसदानमभेत्ता चारणस्य प्रमर्दकः अरिष्टस्य निहन्ता च अक्रूरप्रिय एव च अक्रूररूपश्च अक्रूरप्रिय वन्दितः भगवान् भानुसुतः भगवतः स्वयं उद्धवधोषस्यो सुदूषण विजितः चक्रधिकचञ्चलस्य चलाचलचल विवर्जितः अहङ्कारो पश्चिमतगगनं पृथ्वीजलं वायुवशुद्धितः श्रोत्रं जिह्वत घ्राणमेव वाक्यपीडिताजवनं वायुस्तथैव च शङ्करश्च सर्वज्ञ छान्दिनरः शक्तिप्रियस्तथा भर्ता भक्तिमान् भक्तिवर्धनः भक्तिसुतो भक्तपरा कीर्तिवर्धन कीर्तिदीप्ति च महाकान्ते भक्तिश्चैव दयापरा दानं च दानं दासकर्त च देवप्रिय सुजीमानं सुखदो मोक्षं कर्मस्य सहस्रपात् सहस्रशीर्ष वैद्यस्य मोक्षद्वारं तथैव च प्रजाद्वारं सहस्र एव च शुक्रस्य सुक्रीटि च सुग्रस्य कौस्तुभस्तथा प्रद्युम्नस्य निरुद्धस्य हेग्रीव सूकरा तस्य परशुरामस्य प्रह्लादो बलिरेव च शरणश्चैव नित्य बुद्धो मुक्तो शरीरभूतः कर्दूषणहन्ता च रावणस्य प्रमर्दना सीतापतिश्च तथैव च कुम्भेन जिन्नहन्त कुम्भकर्णप्रमर्दका नरान्तकान्तश्चैव देवान्तकान् विनाशना दुष्टानां च निहन्त सम्भरास्तेव च नरकस्य निहन्त च त्रिशस्य विनाशना यमलार्जुनभेत्त च तपोहितकरसदा वाद्यात्र च वाद्यं च बुद्ध च वरप्रदा सारसारप्रियस्सावरकालहिन्द्रनिकृन्तः अगस्त्यो देवलश्चैव नारदप्रिय प्राणनुपन्त वेदनोरतः सत्त्वं तथा दुदानस्य समानस्य वीर्यं च भिषक तथा कुटस्य स्वच्छरूपस्य सर्वदेह विवर्जितः चक्षुषे इन्द्रियस्य वागिन्द्रिय विवर्जितः हस्तेन्द्रिय विनस्य पादभज विवर्जितः पायुस्तेन्द्रिय विनस्य महापातः विवर्जितः प्रबोधन विनस्य बुद्धे च विवर्जितः चेतस्य विगतस्य प्राणेन च विवर्जितः अपेन विगतस्य विवर्णेन च विवर्जितः दानेन विवर्स्य सामान्य विवर्जितः आकाशेन विहनस्य वायुना विवर्जितः अग्निना च विहनस्य उदकेन विवर्जितः पृथ्वी च विहनस्य शब्देन च विवर्जितः स्पर्शेन च विहनस्य स्वरूप विवर्जितः रागेण विगतस्य वागेन परिवर्जितः शोकेन विगतस्य सतिस्य वचसा परिवर्जितः रजो विवर्जितस्य विकारो षड्वीर्यं च कामेन विगतस्य सुमेन स्क्रोधेन विवर्जितः क्रोधेन विगतस्य दभ्येन च विवर्जितः सूक्ष्मस्य सुष्फलात्मक सुष्फलता विशालता बाधस्य सर्वदृष्टि स्वभगतः प्रकृति स्वभगस्य महतः स्वभगतः उतान स्वभगस्य बुद्धे स्वभगतः इंद्रियाण स्वभगस्य विक्षोभ स्वभगस्य ब्रह्मण स्वभगस्य वरदृष्टि स्वभगतः अगम्य शब्दरूपस्य श्रोत्रगम्यस्थैव च त्वचानगम्यं कुर्मस्य जिह्वानुग्रामस्थैव च घ्राणेन्द्रियामकवाचड्यास अगम्य पाणिगम्य पादगम्य सा आगभ्यो मनसा बुद्धयो ग्राहोति तथा आम बोध्यतो ग्राहतो चेतस ग्राहस शंखपाणिव्यासो गदापाणिस्थैव च शंखपाणिस्य कृष्णस्य ज्ञानमूर्ति परन्तप तपस्वी ज्ञानगम्यो हि ज्ञानी देवस्य ज्ञेयस्य ज्ञेयहीनस्य ज्ञेयदिव्यज्ञेयरूप भावभवकारो भावभव्य भवकारो भवनभवनासन गोविन्दो गोपतिश्चो सर्वगोप सुप्रदं गोपालो गोपतिश्चैव गोमूर्ति गोपेन्द्रनिष्ठिं सौरस्य जनार्दन अरण्य बृहद भानु बृहद दीप्तिस्थैव च दामोदरी श्रीकालस्य कालस्य कालविवर्जितः त्रिसन्धु
परन्तु यदा प्रजद्वारं ते विक्रमदण्डहस्तन्दहोटदण्डकितदण्डकः सामवेदस्थपायो सामरूपी च समागमः सामवेदहर्षवर्ग सुकृति सुरीतुः अथर्ववेदस्य पायो हर्षायो च एव च ऋग्रूपिरेव गिजयो ऋग्वेदे सुप्रतिष्ठितः यजुर्वेद विदेकपात् बहुस्पाश सुपाश्चैव तथैव च सहस्रपात् चतुष्पाश्च द्विपाश्च स्मृतिर्यामो यमो बलि सन्यासी च संन्याससूत्राश्रम एव च ब्रह्मचारी गृहस्थ वानप्रस्थ भिक्षुका। कुछ ज़्यादा लेट हो गया क्या? ब्राह्मण क्षत्रियो वैश्य शूद्रो वर्णस्थैव च शीलसम्पन्नो दुःस्थले प्रवर्जितः मोक्षितात्मसमष्टिशस्त्रो स्वतपूजका पूज्यवाकरं च वाक्यं तु वाचका वेदव्याकरणं वाक्यं च तु वाचिका वाक्यगमः तीर्थवासी तीर्थवासी तीर्थवित् तीर्थादिभूतिसङ्करस्य निरुत्तं तत्त्वं च प्राणस्य प्रवीण च लक्ष्य च गायत्री च गदाधर सालग्राम निवासी सालग्रामस्थैव च जलासायी योगसायी शेषसायी कुशेशैव मेवृत च कार्य च कारणं पृथ्वीधर प्रजापति स काम्यं कामिता विराटा सम्राट सर्वो रथसार्थी बलं धनिधन प्रतो धन्यो यादवाना हि तेरधा अर्जुनस्य प्रचैव अर्जुनो भीमैव च पराक्रमोदुर्गस्य सर्वशास्त्रविशारदः सरस्वतो महाभीष्म परिजातः तथा अमृतस्य पिता च चिरमेव च इन्द्रियाजात्मा गुप्त गोवर्धनः सदा कंसस्य नासनात्मा द्वित्वो हस्तिनासनः शिशिविशिष्टप्रसन्नं सर्वलोकन्यासनः मुद्रमुद्रकृष्य सर्वमुद्र विवर्जिता देहि देहितात्मतैव च नियामकम् श्रोतश्रवणं तथा त्वक्तिश्रवणस्पर्शात्मस्पर्शनं रूपप्रदर्शः चक्षुः नियन्ता चक्षुषः देशं च तु यावात्मरसनियामकः घ्राणमतु घ्राणितघ्राणनियामकः वक्तवक्त च वक्तवचनं विडवणिकानिकपाणिस्थ्यो नियामकः पादस्य गन्तगं तथा नियन्तपादविश्वपादभागः च विसर्गित नियन्त च सुखं तथा उपसस्य नियन्त च तदात्मकः शत्रुघ्नकार्तिवीर्य दत्तात्रेयस्य च लर्कसहितस्य कार्तिवीर्य निहर्विषः कारणेमिर्महार्णेमिः मेघपतिस्य धनपूर्णरूपी च धनरूपप्रवर्तकः कर्मरूपस्य देविकी पुत्र उत्तमा देवी नंदो रेहणीयो प्रिय एव च वासुदेवप्रस्य वासुदेवस्य तथा दुन्दुभिरासरूपस्य पुष्पहास्तैव च अट्टासुरस्य सर्वधिक चरोचराचेत सत्यस्य सत्याग्रप्रियोपरा रुक्मिणस्य पतिस्य रुक्मिणीवल्लभस्य तथा गोपीनावल्लभस्य पुण्यश्लोको विसृत विशुकपुण्य गो मुक्षुरो बुद्धस्य रावकृतो ग्राह काजन्मुखमुखला ग्राहस्य विहिंत च ग्रामीण दर्शकस्थ इन्द्रसुखेन्द्रिय च विश्वरूप विशालकृतत्वमेव च अन्तरूपभूतस्य देवनांसनं सुसुप्तस्य सुसुप्तस्थानं स्थानं तैव च जगतस्य जगतस्थानं जगति तथा स्वप्नस्थानं स्वप्नस्य च जगतः स्वप्नस्य विभिन्न च विज्ञानं जीवनं जीवति तथा भुवनाधिपति भुवनस्य नियामकः पतालवासी पतालं सौरजनिवासनं परमानन्दरूपी च धर्माणां च प्रवर्तकः सुरभूतुर्लभश्चैव प्राणायामप्रसदः प्रत्याहारोधारकश्चैव प्रत्याहारप्रसदः प्रमुखान्तिकः ग्राहस्य गौरसरस्सुचिर्भिष्टुता वटकारो वटसो सदा सदा रति सदा भक्ता नन्द्यत भोक्ता बोद्ध भविता तथा ज्ञानात्मचैव देहात्मा भूमा सर्वेश्वर नदी नन्दी च नन्दिनो भरतरुत्नासन चक्र श्रीपति निपति निपाण चक्र विदनम ईश्वर सविद्यमानं द्वारिका संहिता पुष्कर पुष्करदीप एव च भरतो जनको जन्य सर्वकार विवर्जितः निराकारो निरमितो निरन्तको निराश्रयः इति नाम सहस्रते वृषभध्वजकीर्तितं देवस्य विष्णुरिष्य सर्वपापविनाशनं पठनं द्विजस्य विष्णुत्वं क्षत्रियोजयमाप्नुयात् वैश्यो धनं सुखं शूद्रो विष्णुभक्तिसमन्विता। सब्सक्राइब बाय।